श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ एकादशोऽध्यायः। विश्वरूप संदर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतौ विस्तरसो मया तत्त्वः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतज्जदात्तस्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसेदि तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयामात्मनव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादिच्छान् वसुं रुद्राम् अश्विनो मरुतस्तदा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृत्स्नं पश्याज्य सचराचरं मम देहि गुडाकेश यच्छन्या द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरं। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोज्जतायुधं दिव्यमालाम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेज्जुग पदाच्युता यदि भासदृशी स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः विस्मयाविष्टो हृष्टुरोमा धनञ्जय प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुनोवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तदा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषीश्च सर्वानुरगाञ्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं ज्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रविदितं महात्मन् अमीहि त्वां सुरसङ्गा विसन्ति केचिद्भीताः प्राज्वलयो गृह्णन्ति स्वस्ति चुक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्यां विश्वेस्विनो मरुतश्चोष्म पास्या गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुरुपादं बाहूदरं बहुद्रष्टाकराळं दृष्ट्वा लोका प्रविदितास्तदाहं नभस्पृशं दीप्तमनेकवर्णं ध्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णु द्रष्टाकराळिन च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी चित्वां धृतराष्ट्रस्य पुत्राः
सर्वे सहैवानसि बालसङ्गैः भीष्मोद्रोणस्तूतपुत्रस्तदा दासौ सहस्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विसन्ति द्रष्टाकराळानि भयानकानि केचिद्विलग्नादशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यदा नदीनां बहवो वेगाः समुद्रमेवाभिमुखा द्रवन्ति तदा तवामि नरलोकवीराः विसन्ति वक्त्राण्यपि विज्वलन्ति यदा प्रदीप्तं ज्वलनं पतङ्गा विसन्ति नासाय समृद्धवेगाः तदैव नासाय विसन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलीह्यसेग्रसमानः समन्तात् लोकान् समग्रान् वदनैज्ज्वलद्भिः तेजोभिरापूर्व जगत्समग्रं भासस्तवोग्राः प्रतिपन्ति विष्णु अख्याहिमेको भयानुग्रहरूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाज्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयं कृतं प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता पृच्छनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभ्यस्व जित्वा शत्रून् भुक्ष्व राज्यं समृद्धं मयि वेते निहता पूर्वमयमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तदान्यानपि योधवीरान् मया हतास्त्वं जहिमा व्यधिष्ठा यज्जस्वते जेतासि रणे सपत्नान् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्य च नुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नमेरन्महात्मन् गरीयसे ब्रह्मणो व्याधिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्पत्परं यत् त्वमादिदेवः पुरुषं पुराणः त्वमस्य विश्वस्य परं निदानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्वमोऽग्निर्वरुण शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे शकेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽधव्याप्यच्युत तस्य मक्षं तक्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूजस्य गुरुर्गिरीयान् न तत्त्वस्वमोत्सभ्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीसमीढ्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियारार्हसि देव सोढुम् अदृष्टपूर्वं वृषितोऽस्मि दृष्ट्वा भयेन च प्रविदितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाज्यं यन्मे त्वन्नेन अदृष्टपूर्वं न वेदयज्ञाच्च यन्नैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः सख्यहं लोके
ద్రష్టుం త్వదన్యేన కురు ప్రవీర మాతే వ్యదామా చ విమూఢభావో దృష్ట్వా రూపం ఘోరమీదృద్మమేధం వ్యపేతభిః ప్రీతమానః పునస్త్వం తదేవ మే రూపమిదం ప్రపశ్య. సంజయ ఉవాచ ఇత్యర్జునం సదోక్ష్య స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ పీతమేనం భూత్వా పునః సౌమ్య వపురాత్మహాత్మా. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృతః సచేతః ప్రకృతిం గతః. శ్రీభగవానువాచ సుదర్దస్యమిదం రూపం దృష్టువానపి వానసి యన్మమ దేవాప్యస్య రూపస్య నిత్యం దర్శనకాంక్షిణః నాహం వేదైర్న తపసా న దానేన న చేజ్జయా శక్య ఏవం విదో దృష్టవానసి మాం యదా భక్త్యా త్వనన్యయా శక్య అహమేవం విదోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టు చ పరంతప. మత్కర్మ కృన్మత్పరమో మద్భక్తః సంగవర్జితః నిర్వైరः సర్వభూతేషు యస్య మామేతి పాండవ. ఓం తత్సత్. ఇది శ్రీమద్భగవద్గీతాసుపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే విశ్వరూపదర్శన యోగో నామ ఏకాదశోऽధ్యాయः. అద ద్వాదశోऽధ్యాయः భక్తియోగः. ఏవం సతతయుక్తాయే భక్తా స్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. శ్రీభగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాః ते मे युक्ततमामताः. ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिंचं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ. मय्यावेशितचेतसां मय्येव मनादस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः. अधचित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगी मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वं सिद्धिमवाप्स्यसि अदैतदप्यशक्तोऽसि कर्तुं मज्जोगमाश्रितः. सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ध्यानं विशिष्यते. ध्यानात् कर्मफलत्यागः त्यागाश्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः. मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः. यस्मान्नो द्विजते लोको लोकानो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः. अनपेक्षः सुचित्तक्षः उदासीनो गतव्यदः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः. यो न हृष्यति न द्वेष्टि न काङ्क्षति न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यस्य मे प्रियः. समशत्रौ च मित्रे च तदा मानावमानयोः शीतोष्णः सुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्थितिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः. भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमृदं यदोक्तं वर्युपासते श्रद्धदानामत्परमाः भक्तास्तेतीव मे प्रियाः. ओं तत्सत्. इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः.